अस्यां सभायाम् उपस्थितान् अध्यक्षान् नमस्करोमि। तथैव मम गुरु श्रीनिधिपेटि गुरुशरणान् नमस्करोमि। अध्यक्षान् नमस्करोमि। मम नाम गुरुराज उपाध्याय। अहं हुब्बळ्ळि नगरे वसामि। इदानीम् अहं रामायणे बालकाण्डे 38 श्लोकस्य अनुवादं करोमि। सकाममनवाप्यैव रामपाद उपस्पृशन् नन्दिग्रामे अकरोत् राज्यं रामागमनकाङ्क्षया। इदानीं पदच्छेदं वदामि। सः कामम् अनवाप्य एव रामपादौ उपस्पृशन् नन्दिग्रामे अकरोत् राज्यं रामागमनकाङ्क्षया। इदानीं पदस्वरूपं वदामि। सः दकारान्त पुल्लिंग तद् शब्दस्य प्रथमा विभक्ति एकवचनं, कामम् अकारान्त पुल्लिंग काम शब्दस्य द्वितीया विभक्ति एकवचनं। अनवाप्य अव उपसर्गपूर्वकात् अपलृगवाप्तौ लेप् भवति। न अवाप्य अनवाप्य एव अव्ययं भवति। रामपादौ अकारान्त पुल्लिंग द्वितीया विभक्ति द्विवचनं रामशब्दस्य रामपाद शब्दः। उपस्पृशन् दकारान्त पुल्लिंग प्रथमा विभक्ति एकवचनम् उपस्पृशत् शब्द। स्पृश संस्पर्शने धातोः उपसर्गपूर्वकात् शत्रुप्रत्ययान्त शब्दः। नन्दिग्रामे अकारान्त पुल्लिंग सप्तमी विभक्ति एकवचनं नन्दिग्राम शब्दः। अकरोत् दुक्रुण्यकरणे धातुः कर्तरि लङ् लकार प्रथमा पुरुष एकवचनं भवति। अकरोत् अकुरुताम् अकुर्वन् इति रूपं। राज्यम् अकारान्त नपुंसकलिंग द्वितीया विभक्ति एकवचनं रामागमनकाङ्क्षया। आकारान्त स्त्रीलिंग तृतीया विभक्ति एकवचनम्। इदानीं सन्धीन् वदामि। सः कामं मध्ये विसर्गसन्धि विशेष नियमानुसारेण विसर्गलोपः भवति। अनवाप्य एवं मध्ये वृद्धिसन्धि भवति। अनवाप्यैव रामपादौ उपस्पृशन् अत्र यान्तावान्त आदेशसन्धि भवति। नन्दिग्रामे अकरोत् पूर्वरूपसन्धि भवति। अकरोत् राज्यं मध्ये जष्टुसन्धि भवति। अकरोत् राज्यम्। इदानीं समासरूपम् अहं वदामि। रामपादौ रामस्य पादौ रामपादौ। नन्तरं रामागमनकाङ्क्षया। रामस्य आगमनं रामागमनं, रामागमनस्य काङ्क्षा रामागमनकाङ्क्षा, तया रामागमनकाङ्क्षया। इदानीम् अहं तात्पर्यं वदामि। भरतः रामं प्रति उक्तवान्, भवान् राज्यभारं करोतु इति। रामः न अङ्गीकृतवान्। इदानीं भरतः कामं न प्राप्तवान्। सः रामस्य पादुके स्वीकृतवान्। पादुकयोः सेवां नित्यं कुर्वन् भरतः नन्दिग्रामे स्थितवान्। अयोध्यानगरं न गतवान्। नन्दिग्रामे स्थित्वा भरतः राज्यभारं कृतवान् इति तकारान्त पुल्लिंग उपस्पृशत् शब्दः। उपस्पृशन् उपस्पृशन्तौ उपस्पृशन्तः उपस्पृशन्तम् उपस्पृशन्तौ उपस्पृशतः उपस्पृशता उपस्पृशते उपस्पृशतः उपस्पृशतः उपस्पृशति उपस्पृशद्भिः उपस्पृशताम् उपस्पृशत्सु उपस्पृशतोः उपस्पृशद्भ्याम् उपस्पृशद्भ्यः। सर्वेभ्यः नमस्कारः। अध्यक्षपादान् नमस्करोमि। मम गुरुचरणान् नमस्कारः। धन्यवादः।